अविद्यादगता सोऽपि चिक्षेपचण्डिका पति सापि देवी त्रिशूलेन भिन्नवस्पतमागता। ततः परशुहस्तं तमयं तदद्य पुङ्गव आहत्य देवी बाणोऽभियमातायत भूतले। तं तस्मिन् बाधिते भूमो निशुम्भाविमविक्रमे भातरतरपि संक्रुद्धौ प्रदटु हन्तु अम्बिकाम्। सारथस्तातया चर्चै गृहीता परमायुधै भुजैगश्चेभ्येऽतुलै त्यक्तशेषमभूनव। तमयन्त समालक्ष्य देवी सङ्गमदा तत जसच्चापि धनुषचकरातिमदुस्सहम्। प्रयावासनकुपनिजभण्डासुरेण च समस्तदच्चसन्यानं तेजवन्तविदायिनाम्। ततसिंह महानादात्यादितेज महामदै पुरयावासनगणगणदैव दिशो दिशः। ततोत्कारि समर्पद्य गगनं ध्यापताण्डजलाभ्यन्तनिनादेन प्रक्षेण तिरोहिता। सिंहनादेन संपश्य व्यक्ततोपतयन्तरमनिर्घातन समघोरदितमानवनिपते। तं सुन्दमुक्तं जलां देवी सुम्बस्तत्त्वयि काली शिवदूते मृगाधिपैः। मार्कण्डपुराणे सावर्ण्यमन्वन्तरदेवी महात्म्ये निशुम्भोद्धारः। उत्पात्त हेमरुचिरां रविचन्द्रवह्नि नेत्राधनुसरजुतां कुशपाशशूलं रम्यै भुजैश्च दधतिं।